अथ 50 सर्गः। सहताराङ्गदाभ्याम् तु सङ्गम्य हनुमान् कपिः विचिनोति च विन्ध्यस्य गुहाश्च गहनानि च सिंहशार्दूलजुष्टाश्च गुहाश्च परितस्तदा विषमेषु नगेन्द्रस्य महाप्रस्रवणेषु च आसेदुस्तस्य शैलस्य कोटिम् दक्षिणपश्चिमाम् तेषाम् तत्रैव वसताम् सकालो व्यत्यवर्तत स हि देशो दुरन्वेष्यो गुहागहनवान् महान् तत्र वायुसुतः सर्वम् विचिनोति स्म पर्वतम् परस्परेण रहिता अन्योन्यस्याविदूरतः गजो गवाक्षो गवयः शरभो गन्धमादनः मैन्दश्च द्विविदश्चैव हनूमान् जाम्बवानपि अङ्गदो युवराजश्च तारश्च वनगोचरः गिरिजालावृतान् देशान् मार्गित्वा दक्षिणाम् दिशम् विचिन्वन्तस्ततस्तत्र ददृशुर्विवृतम् बिलम् दुर्गमृक्षबिलम् नाम दानवेनाभिरक्षितम् क्षुत्पिपासापरीतास्तु श्रान्तास्तु सलिलार्थिनः अवकीर्णम् लतावृक्षैर्ददृशुस्ते महाबिलम् तत्र क्रौञ्चाश्च हंसाश्च सारसाश्चापि निष्क्रमन् जलार्द्राश्चक्रवाकाश्च रक्ताङ्गाः पद्मरेणुभिः ततस्तद्बिलमासाद्य सुगन्धिदुरतिक्रमम् विस्मयव्यग्रमनसो बभूवुर्वानरर्षभाः सञ्जातपरिशङ्कास्ते तद्बिलम् प्लवगोत्तमाः अभ्यपद्यन्त संहृष्टास्तेजोवन्तो महाबलाः नानासत्त्वसमाकीर्णम् दैत्येन्द्रनिलयोपमम् दुर्दर्शमिव घोरम् च दुर्विगाह्यम् च सर्वशः ततः पर्वतकूटाभो हनूमान् मारुतात्मजः अब्रवीद्वानरान् घोरान् कान्तारवनकोविदः गिरिजालावृतान् देशान् मार्गित्वा दक्षिणाम् दिशम् वयम् सर्वे परिश्रान्ता न च पश्याम मैथिलीम् अस्माच्चापि बिलाध्वंसा क्रौञ्चाश्च सहसारसैः जलार्द्राश्चक्रवाकाश्च निष्पतन्ति स्म सर्वशः नूनम् सलिलवानत्र कूपो वा यदि वा ह्रदः तथा चेमे बिलद्वारे स्निग्धास्तिष्ठन्ति पादपाः इत्युक्तास्तद्बिलम् सर्वे विविशुस्तिमिरावृतम् अचन्द्रसूर्यम् हरयो ददृशूरो महर्षणम् निशाम्य तस्मात् सिंहांश्च तांस्तांश्च मृगपक्षिणः प्रविष्टा हरिशार्दूला बिलम् तिमिरसंवृतम् न तेषाम् सज्जते दृष्टिर्न तेजो न पराक्रमः वायोरिव गतिस्तेषाम् दृष्टिस्तमसि वर्तते ते प्रविष्टास्तु वेगेन तद्बिलम् कपिकुञ्जराः प्रकाशम् चाभिरामम् च ददृशुर्देशमुत्तमम् ततस्तस्मिन् बिले भीमे नानापादपसङ्कुले अन्योन्यम् सम्परिष्वज्य जग्मुर्योजनमन्तरम् ते नष्टसंज्ञास्तृषिताः सम्भ्रान्ताः सलिलार्थिनः परिपेतुर्बिले तस्मिन् कञ्चित्कालमतन्द्रिताः ते कृशादीनवदनाः परिश्रान्ताः प्लवङ्गमाः आलोकम् ददृशुर्वीरा निराशा जीविते यदा ततस्तम् देशमागम्य सौम्यावितिमिरम् वनम् ददृशुः काञ्चनान् वृक्षान् दीप्तवैश्वानरप्रभान् सालाम् स्थालाम् स्तमालांश्च पुन्नागान् मञ्जुलान् धवान् चम्पकान्नागवृक्षांश्च कर्णिकारांश्च पुष्पितान् स्तबकैः काञ्चनैश्चित्रैरक्तैः किसलयैस्तथा आपीडैश्च लताभिश्च हेमाभरणभूषितान् तरुणादित्यसङ्काशान् वैदूर्यमयवेदिकान् बिभ्राजमानान् वपुषा पादपांश्च हिरण्मयान् नीलवैदूर्यवर्णाश्च पद्मिनीः पतगैर्वृताः महद्भिः काञ्चनैर्वृक्षैर्वृता बालार्कसन्निभैः जातरूपमयैर्मत्स्यैर्महद्भिश्चाथ पङ्कजैः नलिनीस्तत्र ददृशुः प्रसन्नसलिलायुताः काञ्चनानि विमानानि राजतानि तथैव च तपनीयगवाक्षाणि मुक्ता जालावृतानि च
हैमराजत भौमानि वैदूर्यमणिमन्ति च ददृशस्तत्र हरयो ग्रहमुख्यानि सर्वशः पुष्पितान् फलिनो वृक्षान् प्रवालमणिसन्निभान् काञ्चनभ्रमरांश्चैव मधूनि च समन्ततः मणिकाञ्चन चित्राणि शयनान्यासनानि च विविधानि विशालानि ददृशुस्ते समन्ततः हैमराजतकांस्यानाम् भाजनानाम् च राशयः अगुरूणाम् च दिव्यानाम् चन्दनानाम् च सञ्चयान् शुचीन्यभ्यवहाराणि मूलानि च फलानि च महार्हाणि च यानानि मधूनि रसवन्ति च दिव्यानामम्बराणाम् च महार्हाणाम् च सञ्चयान् कम्बलानाम् च चित्राणामजिनानाम् च सञ्चयान् तत्र तत्र च विन्यस्तान् दीप्तान् वैश्वानरप्रभान् ददृशुर्वानराः शुभ्रान् जातरूपस्य सञ्चयान् तत्र तत्र विचिन्वन्तो बिले तत्र महाप्रभाः ददृशुर्वानराः शूराः स्त्रियम् काञ्चिददूरतः ताम् च ते ददृशुस्तत्र चीरकृष्णाजिनाम्बराम् तापसीम् नियताहाराम् ज्वलन्तीमिव तेजसा विस्मिता हरयस्तत्र व्यवतिष्ठन्त सर्वशः पप्रच्छ हनुमांस्तत्र कासि त्वम् कस्य वाबिलम् ततो हनूमान् गिरिसन्निकाशः कृताञ्जलिस्तामभिवाद्य वृद्धा पप्रच्छ का त्वम् भवनम् बिलम् च रत्नानि चेमानि वदस्व कस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 50 सर्गः।